ॐ जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च योगीन्द्राणां च योगीन्द्र गुरूणां गुरवे नमः। मृत्युस्वरूपेण मृत्युसंसारखण्डन मृत्योरीश मृत्युबीज मृत्युञ्जय नमोऽस्तुते। कालरूपः कलयतां कालकाले सकारण कालादतीत कालस्थ कालकाल नमोऽस्तुते। गुणातीत गुणाधार गुणबीज गुणात्मक गुणीश गुणिनां बीज गुणिनां गुरवे नमः। ब्रह्मस्वरूप ब्रह्मज्ञ ब्रह्मभावन तत्परः ब्रह्मबीज स्वरूपेण ब्रह्मबीज नमोऽस्तुते। इति स्तुत्वा शिवं नत्वा पुरस्तस्थो मुनीश्वरः दीनवत्सा सुनेत्रस्य पुलकाञ्चितविग्रहः। असितेन कृतं स्तोत्रं भक्तियुक्तस्य यः पठेत् वर्षमेकं हविष्यासि शङ्करस्य महात्मनः। स लभेद्वेष्टवं पुत्रं ज्ञानिनं चिरजीवनं भवेदनाढ्यो दुःखी च मुको भवति पण्डितः। आभार्यो लभते भार्यां सुशीलां च पतिव्रताम् इह लोके सुखं भुक्त्वा यात्यन्ते शिवसन्निधम्। इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसा स्वपुत्राय सीताया दत्तमुत्तमम्।